ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं साम्प्रतं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणा संस्कृतविद्यापीठे आदर्शमहाविद्यालये साहित्यविभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अहं भवतां समेषां पुरस्तात् काव्यप्रकाशस्य नवमं पाठं प्रस्तौमि। अस्मिन् नवमे पाठे काव्यप्रकाशस्य तृतीयोल्लासे ये बिन्दवः आगताः वर्तन्ते तेषां बिन्दूनाम् उपरि चर्चा भविष्यति। भवन्तः इतः पूर्ववर्तिनि पाठे शब्दस्य प्रकारत्रयं पठितवन्तः आसन्। शब्दाः त्रिविधाः भवन्ति: वाचकः, लाक्षणिकः, व्यञ्जकश्च। एतेषां शब्दानाम् अर्थापि पृथक् पृथक् भवन्ति। वाच्यः, लक्ष्यः, व्यङ्ग्यश्च। अर्थात् वाचकस्य शब्दस्य अर्थः वाच्यः कथ्यते, लाक्षणिकस्य शब्दस्य अर्थः लक्ष्यः कथ्यते, व्यञ्जकस्य शब्दस्य अर्थः व्यङ्ग्यः कथ्यते इति रूपेण अर्थानां प्रकारः भवति। वाचकः शब्दः यया शक्त्या बोध्यते तस्याः शक्तेः नाम अभिधा वर्तते। लाक्षणिकः शब्दः यया शक्त्या बोध्यते तस्याः शक्तेः नाम लक्षणा वर्तते। व्यञ्जकः शब्दः यया शक्त्या ज्ञायते बोध्यते वा तस्याः शक्तेः नाम व्यञ्जना वर्तते। इयं व्यञ्जना द्विविधा वर्तते: शाब्दीमूला व्यञ्जना, आर्थिमूला व्यञ्जना। इयं शाब्दीमूला व्यञ्जना या वर्तते, या हि प्रथमा वर्तते, सापि द्विविधा वर्तते: अभिधामूला व्यञ्जना, लक्षणामूला व्यञ्जना। तत्र अभिधामूलायाः व्यञ्जनायाः उदाहरणं भवन्तः भद्रात्मनो दुरधिरोहतनोर्विशाल वंशोन्नतेः कृतशिली मुखसंग्रहस्य इत्यादि रूपेण पठितवन्तः। तदनन्तरं लक्षणामूलायाः व्यञ्जनायाः उदाहरणं भवन्तः गङ्गायां घोषः इति रूपेण पठितवन्तः। तावता पाठस्य समाप्तिः अभवत्। आर्थिव्यञ्जनायाः वर्णनम् अवशिष्टमासीत्। तस्याः आर्थिव्यञ्जनायाः वर्णनं प्रस्तूयमान पाठेन क्रियते। भवन्तः सावधानेन प्रस्तूयमानम् एनं पाठम् आर्थिव्यञ्जनाविषयकं शृण्वन्तु, जानन्तु। आर्थिं व्यञ्जनां निरूपयन् मम्मटो ब्रूते अर्था प्रोक्ताः पुरा तेषाम् अर्था वाच्यलक्ष्यव्यङ्ग्याः तेषां वाचक लाक्षणिक व्यञ्जकानाम्। अर्थात् ये वाचक लाक्षणिक व्यञ्जकाः शब्दाः तेषां ये अर्थाः वाच्यलक्ष्यव्यङ्ग्याः ते पूर्वम् एव वर्णिताः। वाचक शब्दस्य अर्थः वाच्यः कथ्यते, लाक्षणिक शब्दस्य अर्थः लक्ष्यः कथ्यते, व्यञ्जक शब्दस्य अर्थः व्यङ्ग्यः कथ्यते साहित्यशास्त्र विशारदैः। अतः इदानीं तेषां वाच्यलक्ष्यव्यङ्ग्यभूतानाम् अर्थानामपि व्यञ्जकता प्रोच्यते, अर्थव्यञ्जकतोच्यते। यद्यपि अर्थव्यञ्जकता कथं भवति इति विषयं संक्षेपेण मम्मटानुसारं भवन्तः पूर्वम् एव पठितवन्तः आसन्। अर्थात् वाचक लाक्षणिक व्यञ्जक शब्दानां ये वाच्यलक्ष्यव्यङ्ग्यरूपाः अर्थाः भवन्ति तेषामपि वाच्यलक्ष्यव्यङ्ग्यभूतानाम् अर्थानां व्यञ्जकता भवति। तत्र वाच्यस्य व्यञ्जकता विषये भवन्तः द्वितीयोल्लासस्य अधो लिखितम् उदाहरणं पठितवन्तः। मातर्गृहोपकरणं मध्ये नास्तीति खलु साधितं त्वया तदभण किं करणीयम् एवमेव न वासरस्थायी। पुनश्च लक्ष्यव्यञ्जकता साधयन्ती सखी सुभगं क्षणे क्षणे दूनासि मत्कृते सद्भाव स्नेह करणीय सदृशकं तावत् विरचितं त्वया। पुनश्च व्यङ्ग्यस्य व्यञ्जकतां भवन्तः इत्थं ज्ञातवन्तः यत् पश्य निश्चल निस्पन्दा विशनिपत्रे राजते बलाका निर्मल मरकत भाजन परिस्थिता शंख सूक्तिरिव। किन्तु इदम् अर्थानां व्यञ्जकत्व प्रतिपादनं तत्र द्वितीयोल्लासे प्रसङ्गवशात् आपतितं, यच्च संक्षेपेण भवन्तः पठितवन्तः। इदानीं प्रसङ्गवशात् इमाम् अर्थव्यञ्जकतां भवन्तः विस्तरेण पठिष्यन्ति। इयम् अर्थव्यञ्जकता कीदृशी इत्याकाङ्क्षायां मम्मटेन निरूप्यते। अर्थव्यञ्जकता प्रकार निरूपणम्। वक्तृबोधव्यकाकूनां वाक्यवाक्यान्यसन्निधिः प्रस्तावदेशकालादिर्वैशिष्ट्यात् प्रतिभाजुषां सोऽर्थस्यान्यार्थधीर्हेतुः व्यापारो व्यक्तिरेव सा। मम्मटः आर्थिं व्यञ्जना विभजते 10 भेदैः। यथा वक्तृवैशिष्ट्यात् अर्थव्यञ्जकता, बोधव्यवैशिष्ट्यात् अर्थव्यञ्जकता, काकुवैशिष्ट्यात् अर्थव्यञ्जकता, वाक्यवैशिष्ट्यात् अर्थव्यञ्जकता, वाच्यवैशिष्ट्यात् अर्थव्यञ्जकता, अन्य सन्निधि वैशिष्ट्यात् अर्थव्यञ्जकता, प्रस्ताव वैशिष्ट्यात्
अर्थव्यंजकता, देश वैशिष्ट्यात् अर्थव्यंजकता, काल वैशिष्ट्यात् अर्थव्यंजकता, आदिपदेन व्यज्यमाना चेष्टादि वैशिष्ट्यात् अर्थव्यंजकता। तत्र वक्तृवैशिष्ट्यभेदेन अर्थव्यंजकता यथा भवति तथा उदाहरणं भवतां पुरस्तात् उपस्थाप्यते। यः परप्रतिपत्तये वाक्यम् उच्चारयति सः वक्ता, स च कविः तन्निबद्धो नायकादिश्च। यत्र वक्ता स्वकथनकौशलेन किमपि कथ्यं निगीरति तच्च कथ्यं वाच्यार्थतया न प्रादुर्भवति, वाच्यार्थबोधनान्तरं स्फुटति, तत्र वक्तृवैशिष्ट्यकारणेन अर्थव्यंजकता उत्पद्यते। यथा अतिपृथुलं जलकुम्भं गृहीत्वा समागतास्मि सखितुरितं श्रमस्वेदसलिलनिःश्वासनिःसः विश्रामयामि क्षणम्। अत्र चौर्यरतगोपनं विद्यते। एतस्य श्लोकस्य तावत् अन्वयं पश्यन्तु, येन अर्थनिर्धारणे भवतां कृते सौकर्यं स्यात्। सखी अतिपृथुलं जलकुम्भं गृहीत्वा त्वरितं समागता अस्मि, अतः श्रमस्वेदसलिलनिःश्वासनिःसः क्षणं विश्रामयामि। एतस्य श्लोकस्य व्याख्या क्रियते भवतां पुरस्तात्। प्रस्तुते पद्ये जलाहरणवर्त्मनि नदीगहने नायकोपभुक्तायाः घर्म जल निःश्वासादि उपभोगचिह्नेन उपभोगं संभावयन्तीं सखीं संबोध्य कस्याश्चित् उक्तिरियं। सखी इत्यनेन अप्रतार्यत्वम्। अतिपृथुलम् अत्यन्तभारयुक्तम्, अतिशयेन पृथुलं महान्तम् इति अतिपृथुलम्। जलकुम्भं जलपूर्णं कुम्भम् इत्यनेन दुर्वहत्वं द्योत्यते। गृहीत्वा आदाय त्वरितं शीघ्रं न तु शनैः शनैः समागता त्वत्सम्मुखं प्राप्ता अस्मि अहम्। अतिशयितसुकुमारतनुः आभ्यां कारणाभ्याम् अर्थात् अतिपृथुल जलकुम्भधारणात् शीघ्रतया आगमनात् चेति कारणाभ्यां खेदातिशययोग्यता श्रमात् यौ स्वेदसलिलनिःश्वासौ ताभ्यां निःसः निर्बला चलितुम् अक्षमा इति। अतः क्षणं क्षणमात्रं कालं यावत् विश्राम्यामि, विश्रमं करोमि इति भावः। अत्र ईदृशजलकुम्भ वहनजन्य एवायं श्रमः नान्यथा असङ्किष्ठा इति भावः। प्रस्तुते पद्ये व्यङ्ग्यं किमिति प्रश्ने चौर्यरतगोपनम् एव व्यङ्ग्यम्। अर्थात् कापि स्त्रीः जलाहरणाय नदीतटं गतवती, किन्तु सा तत्रैव गहने कुञ्जे सोपनायकेन उपभुक्ता। मार्गे स्वगृहं प्रति निवर्तमानावसरे सा तत् स्वभाववेत्र्या सख्या धृता। सखी इयं मे कदाचित् संभोगजन्यचिह्नं दृष्ट्वा मे रहकृत्यं न जानीयात्, तत्पूर्वमेव सोपभुक्ता नायिका स्वकथन वैशिष्ट्येन अर्थात् वक्तृवैशिष्ट्येन समस्तमपि चौर्यकृत्यं निगूहति। पद्येऽस्मिन् वाच्यार्थः इत्थम् उपस्थापितः यत् तस्य वाच्यार्थस्य सम्यक् अवबोधनानन्तरं चौर्यरतगोपनं व्यज्यते। अर्थात् उपनायकेन उपभुक्तायाः नायिकायाः चौर्यरतगोपनं वाच्यार्थो नास्ति, प्रत्युत तत् वाच्यार्थबोधनानन्तरं व्यञ्जनया वृत्त्या व्यज्यते। अपरा तावत् अर्थव्यञ्जकता वर्तते बोधव्यवैशिष्ट्यभेदेन अर्थव्यञ्जकता। इयं तावत् अर्थव्यञ्जकतायाः द्वितीयः प्रकारः वर्तते। इमाम् अर्थव्यञ्जकतां भवन्तः पठन्तु। बोधनीयः पुरुषो बोधव्यः अर्थात् मम्मटः इदानीम् अर्थव्यञ्जनायाः द्वितीयं भेदं निरूपयति। यथा औनिद्र्यं दौर्बल्यं चिन्तालसत्वं सनिःश्वसितं मम मन्दभागिन्याः कृते सखी त्वामपि परिभवति। अत्र द्वितीयास्तत्कामकोपभोगो व्यज्यते। अन्वयः पश्यन्तु। श्लोकार्थ निर्धारणाय सखी औनिद्र्यं दौर्बल्यं चिन्तालसत्वं सनिःश्वसितं मन्दभागिन्याः मम कृते त्वामपि परिभवति अहः। प्रस्तुतस्य एतस्य पद्यस्य व्याख्या भवतां समेषां पुरस्तात् उपस्थाप्यते। कृत स्वकामुकसंभोगां दूतीं प्रति उपभोगचिह्नैः तं संभोगं ज्ञातवत्याः नायिकायाः उक्तिरियम्। हे सखी, औनिद्र्यं निद्रायाः अनागमनं, दौर्बल्यं शरीरे दुर्बलता, चिन्तालसत्वं चिन्तया आलस्यस्य आगमनं, सनिःश्वसितं निःश्वाससहितं, मन्दभागिन्याः
मंदः भागो भागदेयं विद्यते यस्याः सा मंदभागिनी तस्याः मंदभागिन्याः इत्यर्थः। मम कृते मदर्थं त्वामपि परिभवति त्वामपि पीडयति इत्यर्थः। विरहोत्कण्ठितां मां तावत् परिभवत्येव किन्तु मत्कार्यार्थं गमनागमनादिना कामुकप्रसादने रत्यादि व्यापारेण त्वामपि इति अहः कष्टम्। अहः पदमत्र अव्ययं वर्तते। प्रस्तुत पद्ये इदानीं भवतां पुरस्तात् व्यङ्ग्यं विचार्यते। अत्र दूती बोधव्या तस्या अन्यदापि दृष्ट दुष्टचेष्टायाः वैशिष्ट्यात् वाच्य घटित वाक्यार्थस्य तस्याः स्वकामुकोपभोक्तृत्वम् एषा प्रकाशयति इति सामाजिकान् सहृदयान् प्रति व्यङ्ग्यमिति। नायिकायाः वैशिष्ट्यपूर्वकथनेन सा बोधव्या दूती हृदये स्वापराधं बोधं जानीते। इयं स्थितिः दूत्याः हृदये भ्रमात्मिका वर्तते। अर्थात् नायिकायाः एतादृशकथनेन दूती मनसि चिन्तयति यदीयं मे सखी मत्कृतापराधं ज्ञात्वैव इत्थं ब्रूते। इदानीम् अर्थव्यञ्जकतायाः तृतीयः प्रकारः भवतां पुरस्तात् उपस्थाप्यते। अयं हि काकुभेदः। आर्थिव्यञ्जनायाः तृतीयः प्रकारो वर्तते काकुर्नां ध्वनिर्विकारः। साहित्यदर्पणकारः विश्वनाथः काकुलक्षणम् इत्थं करोति यत् भिन्नकण्ठध्वनिर्धीरैः काकुरित्यभिधीयते। किं वा काकुर्जिह्वा तद्व्यापारविशेषसम्पाद्यत्वात्। इत्थमेव काव्ये कुत्रचित् काकुवैशिष्ट्यादपि अर्थव्यञ्जकता जायते। तस्मादेव कारणात् काकुनामको भेदः काव्ये स्वीकृतः। इदानीम् आचार्य मम्मटस्य अनुसारं काकोः उदाहरणं भवतां पुरस्तात् उपस्थाप्यते। तथा भूतान् दृष्ट्वा नृपसदसि पाञ्चालतनयां वने व्याधैः सार्धं सुचिरमुषितं वल्कलधरैः विराटस्यावासे स्थितमनुचरितारम्भनिभृतं गुरुः खेदं खिन्ने मयि भजति नाद्यापि कुरुषु। एतस्य श्लोकस्य अन्वयः दृश्यताम्। नृपसदसि तथा भूतां पाञ्चालतनयां दृष्ट्वा वने वल्कलधरैः व्याधैः सार्धं सुचिरम् उषितं विराटस्य आवासे अनुचरितारम्भनिभृतं स्थितं गुरुः मयि खिन्ने अद्यापि खेदं भजति न कुरुषु। व्याख्या प्रस्तूयते भवतां समेषां पुरस्तात्। वेडीसंहारे प्रथमाङ्के युधिष्ठिरं प्रति उपालम्भो वर्तते अत्र भीमसेनस्य। नृपसदसि राजसभायां न यत्र कुत्रचित् तथा भूतां स्त्रीधर्मिणीं रजस्वलां दुःशासनाकृष्टवसनकचपासां नग्नीक्रियमाणां पाञ्चालतनयां द्रुपदराजस्य तनयां पुत्रीं न तु यस्य कस्यचित् साधारणस्य पुरुषस्य इति भावः दृष्ट्वा विलोक्य गुरुः खेदं न कृतवान् इत्याश्चर्यम्। तथा च वल्कलधरैः अस्माभिः वने द्वैतवने व्याधैः वनेचरैः सार्धं न तु वानप्रस्थादि मुनिभिः यत् सुचिरम् उषितं तदापि गुरुः खेदं न कृतवान् इत्यपि आश्चर्यम्। तथा च विराटस्य राज्ञः आवासे गृहे अनुचितरूपेण स्वपरिचय गोपनपरेण स्थितं निवासः कृतः तथापि गुरुः खेदं न कृतवान् इत्यपि आश्चर्यम्। किन्तु इदानीं केनापि कारणविशेषेण मयि कुरून् प्रति खिन्ने गुरुः युधिष्ठिरः खेदं भजति कुरुषु न। अत्र गुरोः मयि खेदः न योग्यः प्रत्युत कुरुषु योग्यः इति काक्वा प्रकाश्यते। अत्र काकुद्वारा अयं प्रश्नः समुदेति यत् गुरुः मयि खेदं करोति न च कुरुषु। तथा च प्रश्नेन एतेन सह युधिष्ठिरस्य मयि कोपः न उचितः प्रत्युत कुरुषु योग्यः इत्याकारक प्रतीति अपि जायते। इयं हि प्रतीतिः व्यङ्ग्यरूपा। परन्तु काकुद्वारा यः प्रश्नः उपतिष्ठते तस्य प्रश्नस्य सिद्धये व्यङ्ग्यार्थोऽयं तत्परो जायते। अतः इदं व्यङ्ग्यं न प्रधानीभूतं वाच्यसिद्ध्यङ्ग्यभूतत्वात् तस्मादत्र गुणीभूतकाव्यव्यवहारः प्रवर्ततां न च ध्वनेः काव्यस्य इति भावः। एतस्य काकुवैशिष्ट्येन अर्थव्यञ्जकतायाः रुचिरम् उदाहरणं विश्वनाथोऽपि
ददाति स्वग्रन्थे, यस्य उदाहरणं भवतां काकुसन्दर्भम् इतोपि सम्यक् अवबोधनाय प्रदर्शयामः। गुरुपरतन्त्रतया बत दूरतरं देशमुद्यतो गन्तुम् अलिकुलकोकिलललिते नैष्यति सखी सुरभिसमयेऽसौ। अत्र काचित् प्रोसित भर्तृका स्वसखीं हृदयपीडां निवेदयति। हे सखी, गुरुजनपरतन्त्रत्वात् दूरतरं देशं गन्तुम् उद्यतोऽयं मम पतिः किम् अलिकुलललिते सुरभिसमयेऽपि न एष्यति। अत्र नायिका कथितं न एष्यति काकुकारणेन न एष्यति इति न प्रत्युत एष्यत्येवेति व्यङ्ग्यार्थो द्योत्यते। वाक्य वैशिष्ट्य भेदेन अर्थव्यञ्जकता यथा भवति तथा उदाह्रियते भवतां समेषां पुरस्तात्। तदा मम गण्डस्थलनिमग्नां दृष्टिं नानैषि अन्यत्र इदानीं सैवाहं तौ च कपोलौ न सा दृष्टिः। अत्र नायिका भयेन निकटवर्तिनीम् अन्यां प्रियतमां साक्षात् अपहाय नायिका कपोलगतं तत्प्रतिबिम्बं नायिका मुखावलोकनमिषेण सादरं दृष्ट्वा तत्प्रतिबिम्बापगते तादृशनिरीक्षणनिवृत्तं नायकं प्रति दृष्टिविकारेण ज्ञातरहस्यायाः नायिकायाः उक्तिरियं, हे नायक, तदा तस्मिन् काले न तु अधुना मम सख्याः गेहे आगमनावसरे तत्सौन्दर्यदर्शनाभिलाषिना त्वया मद्भयात् तस्याः प्रतिबिम्बं मम मुखावलोकनव्याजेन द्रष्टुं शक्तः। त्वं मयि नितराम् अनुरक्तः इति मां प्रत्याययितुं तादृशम् अवलोकनं कृतवान् इति भावः। किन्तु इदानीं सैवाहं मम कपोलौ अपि तौ एव स्तः, न तत्र किमपि परिवर्तनं जातं, किन्तु तव न सा दृष्टिः। अत्र मम कपोले प्रतिबिम्बितां मम सखीं पश्यतस्ते दृष्टिः तदा भिन्ना आसीत्, चलितायां तु तस्यां काचित् भिन्नैवाभवत् ते दृष्टिः इत्यहो तव प्रच्छन्न कामुकत्वम् इति व्यज्यते। वाच्य वैशिष्ट्य भेदेन अर्थव्यञ्जकता। उद्देशोऽयं सरसकदली श्रेणी शोभाति सायी उत्कञ्जोत्कर्षाङ्कुरितरमणि बिभ्रमो नर्मदायाः किञ्चैतस्मिन् सुरतसुहृदस्तन्विते वान्ति वाताः येषामग्रे सरति कलिता काण्डकोपो मनोभुः। नायिकां प्रति रत्यर्थिनः कामुकस्य उक्तिरियं, हे तन्वी, एतेन विशेषणेन नायिकायाः मदनवेदनाग्रस्तत्वं व्यज्यते। अयं नर्मदायाः तन्नामकनद्याः उद्देश्यः ऊर्ध्वदेशः उच्चतीरभूप्रदेशः वा तिष्ठति। कीदृशः उद्देशः इत्यत आह सरसानां स्निग्धानां कदलीनां श्रेण्याः पंक्तेः या शोभा तया अतिशायी अतिशयितः। तथा कुञ्जानां लतागृहाणाम् उत्कर्षेण गुञ्जन मधुकर करम्बित कुसुम समृद्ध्यादिरूपेण अंकुरितः तेनोत्पादितः रमणी विभ्रमः शृंगारादि विभ्रमः। अपि च एतस्मिन् प्रदेशे ते मानिनी मान भञ्जनेति निपुणत्वेन प्रसिद्धाः सुरतस्य सुहृदः सुरत सुहृदत्वं रति श्रम जन्य खेद हरणेन पुनः पुनः प्रवर्तनया बुद्ध्यं वाताः वायवो वान्ति वहन्ति येषां वातानाम् अग्रे पुरः मनोभू कामः कलितः धृतः अकाण्डे अनवसरे निमित्ता भावेपि कोपो येन तादृशः सन् सरति चलति इत्यर्थः। अत्र नर्मदोद्देश रूपस्य तद्विशेषणीभूत वात कुञ्जादि रूपस्य च वाच्यस्य यथोक्त विशेषणस्य वैशिष्ट्यात् रतार्थम् अस्मिन् स्थाने त्वं प्रविश इति व्यज्यते। अन्य सन्निधि भेदेन अर्थव्यञ्जकता यथा भवति तथा भवतां पुरस्तात् उपस्थाप्यते। नुदत्यनार्द्रमनाः स्वश्रुर् मां गृहभरे सकले क्षणमात्रं यदि सन्ध्यायां भवति न वा भवति विश्रामः। गुरुजन सन्निधानेन विशिष्य वक्तुम् अशक्नुवन्ति काचित् तत्रस्थतया एव सन्निहितम् उपनायकं प्रति संकेतकालसूचनाय प्रतिवेशनीं सम्बोध्य स्वश्रूपालम्भम् आह। अनार्द्रम् अकरुणं मनो यस्याः सा अनार्द्रमनाः अनेन श्रमादि व्याजस्य आलम्बनेनापि नावकाशः इति ध्वन्यते। स्वश्रुः इत्यनेन अनतिक्रमणीयाज्ञता व्यज्यते। सकले समग्रे गृहभरे गृहकार्य निर्वाहे सकले इत्यनेन सार्वकालिकी व्यग्रता।
मां नुदति प्रेरयति यदि क्षणमात्रं विश्रामो विश्रांति भवति तर्हि संध्या काले तदैव अवसरः प्राप्तिः इति भावः। अथवा कदाचित् संध्यायामपि अवसर प्राप्ति न भवति। अत्र संध्या एव संकेतकालः इति गुरुजनादि सन्निधि वैशिष्ट्यात् दूताभिरूपं तटस्थं प्रति संबोध्य सूच्यते। प्रस्ताव वैशिष्ट्य भेदेन अर्थव्यंजकता यथा भवति तथा भवतां पुरस्तात् उपस्थाप्यते। श्रूयते समागमिष्यति तव प्रियोद्य प्रहरमात्रेण एवमेव किमिति तिष्ठति तत्सखी सज्जय करणीयम्। उपपतिं प्रति अभिसर्तुं प्रस्थितां नायिकां प्रति तत्पत्युः आगमन वार्तां श्रुतवत्याः सख्याः जनान्तर सन्निधाने अभिसारण निवारणोक्तिर्यम्। अद्यैव प्रहरमात्रेण तव प्रियः समागमिष्यति इति श्रूयते। तस्मात् कारणात् हे सखी एवमेव तदीय भोजनादि उपयोगी व्यापार राहित्यैव किमर्थं तिष्ठति करणीयं भोजनादिकं सज्जय साधय अद्यैव न तु कालान्तरे इति विद्यते। तत्रापि प्रहरमात्रेण न तु विलम्बेन समागमिष्यति। अत्रोपपतिं प्रति अभिसर्तुं ते गमनं नोचितम् इति कयाचिन् सा नायिका निवार्यते। देश वैशिष्ट्य भेदेन अर्थव्यंजकता यथा भवति तथा भवतां समेषां पुरस्तात् उपस्थाप्यते। अन्यत्र यूयं कुसुमावचायं कुरुध्वमत्रास्मि करोमि सख्यः नाहं हि दूरं भ्रमितुं समर्था प्रसीदतायं रचितोऽञ्जलिर्वः। हे सख्यः यूयं कुत्रापि अन्यत्र गत्वा कुसुमावचायं हस्तेन आदानं कुरुत। अत्राहं कुसुमावचायं करोमि यतो हि अहं दूरं भ्रमितुं न समर्था अतः युष्मान् प्रणमामि मयि कृपां कुरु। सख्योऽन्यत्र सन्ति तेन विविक्तो विजनोऽयं देशः तस्मात् प्रच्छन्न सख्यादिवेशधारी कामुक उपपतिः त्वया अभिसार्यतां प्रेरिताम् इति आश्वस्तां विश्वासपात्रीं प्रियसखीं प्रति देशवैशिष्ट्यात् वेद्यते। अत्र वाच्यार्थो सामान्य सखी विषयः व्यङ्ग्यस्तु प्रिय सखी विषयः इति बुद्ध्यं। कालवैशिष्ट्यभेदेन अर्थव्यंजकता यथा भवति तथा भवतां समेषां पुरस्तात् उपस्थाप्यते। गुरुजन परवश प्रिय किं भणामि तव मंदभागिनी अहकम् अद्य प्रवासं व्रजसि व्रज स्वयमेव श्रोष्यसि करणीयम्। प्रवासं गन्तुम् इच्छन्तं नायकं प्रति नायिकायाः उक्तिरियं। हे गुरुजन परवश प्रिय किं कथयामि अहं त्वां वस्तुतः न त्वं गन्तुम् इच्छसि नाहं प्रेषयितुमेव त्वाम् इच्छामि। तथापि यदि गुरुजन आज्ञा परवशतया अस्मिन् वसन्ते समये त्वं गच्छसि तर्हि गच्छ नाहं निवारयामि त्वां गमनात्। त्वम् अग्रे स्वयमेव करणीयं श्रोष्यसि अर्थात् वसन्तवेलायाम् अस्यां यदि त्वया गम्यते तर्हि त्वद्विरहेण मनागपि जीवितुं न समर्था भविष्यामि। तस्मान् मे मृत्युस्तु भवितैव मृत्योरन्तरं करणीयं स्वयमेव श्रोष्यसि। अत्र अहं त्वदेकशरणत्वात् न जीवामि इति व्यज्यते। चेष्टा वैशिष्ट्य भेदेन अर्थव्यंजकता यथा भवति तथा उदाह्रियते। अर्थव्यंजकता निरूपक कारिकायां यत् आदि पदं वर्तते प्रस्ताव देश कालादेः इत्यत्र तेन आदिपदेन चेष्टायाः परिग्रहो जायते। अत इदानीं भवतां पुरस्तात् चेष्टायाः उदाहरणं समुपनेष्यते। द्वारोपान्तनिरन्तरे मयि त्वया सौन्दर्यसारश्रिया प्रोल्लास्योरुयुगं परस्परसमासक्तं समासादितम् आनीतं पुरतः शिरोंसुकमधः क्षिप्ते चले लोचने वाचस्तत्र निवारितं प्रसरणं संकोचिते दोर्लते। स्वगोचर चेष्टा विशेषेण नायिकाया स्वविषयक भावम् अवधारितवतो नायकस्य सखायं प्रति उक्तिरियं। मयि
द्वारोपान्तस्य द्वारसमीपदेशस्य निरन्तरे सन्निहिते सति सौन्दर्येण सारा श्रेष्ठा श्रीः शोभा यस्याः तादृश्या तया कमनीयतरकान्तया उर्युगं शक्तियुगं प्रोल्लास्य प्रसार्य परस्पर समासक्तम् अन्योन्य संलग्नं समासादितं कृतं शिरोंसुकं शिरः संबंधी वस्त्रं पुरतो अग्रता आनीतम् एतेन गूढ़म् आगच्छ इति व्यञ्जितम् लोचने च अधः नीचैः वा क्षिप्ते संचारिते अनेन सूर्यास्तमयः संकेतकालः इति ध्वनितम् तत्र तस्मिन् काले वाचः वचनस्य प्रसरणं तारत्वं प्रवर्तनं वा निवारयितुं मुखमुद्रणेन अनेन कोलाहलरहिते काले कोलाहलरहितं यथा स्यात् तथा आगन्तव्यम् इति द्योतितम् ततः स्वदोर्लतेऽपि भुजलते संकोचिते संकुच्यमिथः संयोजते अनेन आगमन पारितोषिकम् आलिंगनं करोमि इति ध्वनितम् अत्र चेष्टया प्रसन्नकान्त विषय अभिप्रायः ध्वन्यते मम्मटस्य चेष्टा वैशिष्ट्यस्य उदाहरणं नितान्तम् अश्लीलं प्रतिभाति एतदपेक्षया आचार्य विश्वनाथ चेष्टा वैशिष्ट्यस्य उदाहरणं किञ्चित् मर्यादिततया प्रदर्शयति तदपि भवतां पुरस्तात् प्रकाश्यते येन विषयस्य अस्य अवगमने भवतां कृते सौविध्यं स्यात् संकेतकालमनसं भिटं ज्ञात्वा विदग्धया हसन् नेत्रार्पिताकूतं लीलापद्मं निमीलितम् अत्र नायिका गुरुजनमध्ये तिष्ठति तस्मिन्नेव काले तस्याः उपपतिः संकेतकालं ज्ञातुं द्वारि प्राप्तः अतो मर्यादारक्षणाय सा लीलापूर्वकं स्वहस्तगतं कमलं निमीलितं मुकुलितम् अत्र कमल निमीलनात् संकेतकालः संध्या वर्तते यतो हि संध्यायामेव सूर्यस्य अपगमात् कमलं म्लानतां याति अतः तस्मिन् काले कमलं निमीलितं जायते स एव कालः संकेतकालः इति द्योत्यते एतस्य चेष्टावैशिष्ट्यस्य अत्यन्तं रुचिकरम् उदाहरणद्वयम् आधुनिककाव्यशास्त्री अभिराज राजेन्द्र मिश्रः स्व अभिराज यशोभूषणम् इत्याख्ये ग्रन्थे प्रस्तौति तदपि उदाहरणम् अत्यन्तं रुचिकरं वर्तते भवन्तः तावत् चेष्टा वैशिष्ट्यभेदेन अर्थव्यञ्जकता कथं तावत् भवति इति सन्दर्भं तावत् सरहस्यं जानन्तु इतोपि गूढतया जानन्तु एतदर्थम् एतस्यापि महाकवेः अभिराज राजेन्द्र मिश्रस्यापि उदाहरणद्वयं भवतां समेषां पुरस्तात् उपस्थाप्यते अंके निधाय शिशुकं मयि सम्मुखीने साश्लेष चुम्बन विधिं परिपूरयन्ति सम्मिल्य पद्मकुसुमं त्वरयावगुण्ठं कृत्वा करेणुगतिका मुदमादधे सा कोऽपि नायकः स्वमित्रं स्वप्रणयिन्याः चेष्टां सूचयति मयि सम्मुखीने समक्षम् आयाते सति सा स्वभ्रातृपुत्रम् अंके निधाय पुनः पुनः चुम्बितवती स्वहस्तगतं कमलं च संकुचितं विधाय त्वरापूर्वकं स्वमुखे अवगुण्ठनं कृत्वा करेणुगतिकतया इतस्ततः चलन्ती मुदम् आदधे प्राप्तवती अत्र नायिकायाः सर्वाः चेष्टाः व्यञ्जनया नायकाय संकेतं यच्छन्ति पद्मपुष्पस्य निमीलनात् संध्या वर्तते संकेतकालः अवगुण्ठनेन गुप्तवेशेन आगन्तव्यम् इति सूच्यते करेणुगतिकया इत्यनेन त्वत्पादप्रसारणे निःशब्दता स्यात् इति द्योत्यते मुदमादधे इत्यनेन भाविनः रतिजन्य आनन्दस्य संकेतः व्यज्यते एतादृशोऽर्थः वाच्यो नास्ति प्रत्युत व्यङ्ग्यः अभिराज राजेन्द्र मिश्रवर्यः स्वग्रन्थे आधुनिकदृष्ट्यापि एकम् उदाहरणं ददाति तदपि भवतां ज्ञानाय प्रसङ्गस्य अस्य च सरलतया अवबोधनाय प्रस्तूयते वसंवदो वटुः कश्चिन् मध्ये कक्षं स्वदेशिकम् उद्यम्य तर्जनीं स्वीयाम् इंगितज्ञम् अदर्शयत् अत्र विद्यार्थी कक्षायां स्वतर्जनी अंगुलिं चेष्टा वैशिष्ट्य रहस्यविदे गुरवे प्रदर्श्य स्वमेहनेच्छां प्राकटयत् इदानीं भवतां समेषां पुरस्तात् आर्थिव्यञ्जनायां शब्द सहाय रहस्यम् उपस्थाप्यते काव्यप्रकाशस्य द्वितीयोल्लासे सादिव्यञ्जनायां भवन्तः पठितवन्तः आसन् यत् सादिव्यञ्जनायां शब्दस्य प्राधान्यं भवति
यत् सोऽर्थान्तरयुक्त तथा अर्थोऽपि व्यञ्जकस्तत्र सहकारितया मतः। किन्तु अस्याम् आर्थिव्यञ्जनायाम् अर्थस्य प्राधान्यं भवति, शब्दस्य च गौणता भवति। इदमेव व्यनक्तिममटाचार्यः शब्दप्रमाणवेद्योऽर्थो व्यनक्त्यर्थान्तरं तथा अर्थस्य व्यञ्जकत्वे तत् शब्दस्य सहकारिता। यतः शब्दप्रमाणेन गम्योऽर्थ एव अर्थान्तरं व्यनक्ति, अतः तादृशस्य अर्थस्य अर्थान्तररूपे व्यञ्जकत्वे शब्दस्य सहकारिता भवति। इदानीं भवतां समेषां पुरस्तात् विषयसङ्ग्रहः क्रियते। प्रस्तुत पाठमाध्यमेन भवन्तः आर्थिव्यञ्जनां सोदाहरणां ज्ञातवन्तः। आचार्य मम्मटः आर्थिव्यञ्जनां 10 विधां स्वीकरोति, अर्थात् आर्थिव्यञ्जनायाः 10 विधात्वं प्रतिपादयति आचार्य मम्मटः। तज्जथा वक्तृबोधव्यकाकूनां वाक्यवाच्यान्यसन्निधिः प्रस्तावदेशकालादेर्वैशिष्ट्यात् प्रतिभाजुषां योऽर्थस्यान्यार्थधि हेतुर्व्यापारो व्यक्तिरेव सा। इत्थं मम्मटः आर्थिव्यञ्जनां प्रतिपादयति। आर्थिव्यञ्जनायाः एतस्याः 10 संख्यकायाः 10 उदाहरणानि अपि मम्मटः प्रदर्शयति। तानि च उदाहरणानि भवन्तः पठितवन्तः प्रस्तुतेन अनेन पाठेन। इत्थं वर्णनेन आर्थिव्यञ्जनायाः प्रसङ्गोऽयम् अत्रैव समाप्तिं यति। धन्यवादः।